Now, we will chant the sacred verses of the Saundarya Lahari in praise of Devi Ma. At the very end, we will sing Namaste Namaste, the Prarthana, which is on the last page. Please sit in Vajrasan with hands in Avahaniya Mudra. अब हम माँ की आराधना सौंदर्य लहरी के पाठ से करेंगे। शुरुआत और अंत 25वें श्लोक से करेंगे। सबसे आखिरी में नमस्ते नमस्ते प्रार्थना करेंगे। कृपया वज्रासन में आवाहनीय मुद्रा में बैठ जाइए। त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता हेते शस्वं मुकुलितकरोक्तं समुकुटा शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतः स्वामाराध्या हरिहरविरिञ्च्यादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तदीयान् सम्पासुं तव चरणपङ्केरुहभवम् विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरी कथमपि सहस्रेण शिरसा हरसञ्चुद्येनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरोद्दीपनकरी जडानां चैतन्य स्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधो निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यपाणिभ्याम् अभयवरदो देवतगण स्वमेकानेवासी प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनो हरिस्वामाराध्या प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि शोभमनया स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता धनुपुष्पं मोर्वी मधुकरमयी पञ्चविशिखा वसन्ता सामन्तो मलयमरुदायो धनरथ तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते वनकाञ्चीदामा करिकलभकुम्भस्तनभरा परीक्षीणामध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं श्रेणिमपि दधाना करतले पुरस्तादास्तां न पुरमतिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरभितपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्या कतिचन चिदानन्दलहरी महिमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रुर्मध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारे शरणयुगलान्तर्विगलिते प्रपञ्चं सिञ्चन्ति
कविरपि रसाम्नायमहसा अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भि श्रीकण्ठे शिवयुवतिभिः पञ्चैरपि प्रभिन्नाभिः सम्भो नवभिरपि मूलप्रकृतिभिः त्रयश्चत्वारिंश स्वसुदलकलाश त्रिवलया त्रिरेखाभिः सार्धं तव चरणकोना परिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोक्योत्सुक्यादमरललनायान्ति मनसा तपोभिर्दुष्प्रापा अपि गिरिशसायुज्य पदवीं नरं वशीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठात् त्रुट्यत्काञ्चो विगलितदुधूला युवतयः शितो षट्पञ्चाशद्विसमधिकपञ्चाशदके हुताशे द्वाषष्टि चतुरधिकपञ्चाशदमिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरितिये मयूखास्तेषाम् उपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुभ्रां शशियुतजटाजूटमुकुटां वरद्रासद्रालस्फटिकगुटिकापुस्तककरां सकृन्नत्वां नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा वनितयः कवीन्द्राणां चेतः कमलवनबालातपरुचि भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्यास्तरलतरशृङ्गारलहरी गभीराभिर्वार्भिः विदधति सभारञ्जनमणि सवित्रीभिः वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिः स्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिसुभगे वचोभिर्वा देवी वदनकमलामोदमधुरे तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य ध्वनहरिणशालीन नयना सहुर्वश्यावश्या कति कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हकारार्धं ध्यायेद्वररहिसिते मन्मथकलां ससद्य संक्षोभं नयति वनितायीत्यति लघु त्रिलोकीमप्यासु भ्रमयति रविन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः स सर्वाणां दर्पं शमयति शकुन्तादिपैव ज्वरव्युष्टां दृष्ट्या सुकयति सुधासारसिरया तटिल्लेखा तन्वीं तपनशशिवेश्वानरमयी निषन्नान् नाम उपरि कमलानां तव कला महापद्माटव्यां मृदकमलमायेन मनसा महान् पश्यन्तो ददति परमालादलहरी भवानी त्वं दासे मयि वितरदेशे सकरुणा इति स्तोतुं वाञ्छन्
भवानी त्वमिति यः तदेव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमुकुटनीराजितपदां त्वया रीत्वा वामं वपुरपरिवृतेन मनसा शरीराणां सम्भोरपरमतिशङ्केरितमभूत् तथा हि त्वद्रूपं सकलमरुणाभङ्गिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमुकुटं जगत्सूतिदाता हरिरवति रुद्रः शपयते तिरस्कुर्वन्नेता स्वमपि वपुरीश स्थिरयति सदा पूर्व सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य शनचरितयो भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं समुकुटा विरिञ्चि पञ्चत्वं भजति हरिराप्नोति विरति विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्रामाहिन्द्री विततिरपि सम्मीलति दिशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसो जपो जल्पः शिल्पं सकलमपि मुद्रा विरचनं गति प्रादक्षिण्यं भ्रमणमसनाध्याहुतिविधि प्रणाम संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितं ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशिम् अमन्तं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवक शुभगेयातु चरणे निमज्जन्मज्जीवः करणचरणे शरणतां सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमखाद्या दिविशदः करालं यश्वेदं कबलतवता कालकलना न शम्भोस्तन्मूलं जननि तव ताड्रङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरकेटभविदः कठोरे कोटीरे स्खलसि जैजम्भारिमकुटं प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते चतुष्षष्ट्यातन्त्रे सकलमभिसन्धाय भुवनं स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रे पशुपति पुनस्वनिर्बन्धात् अखिलपुरुषार्थे कघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्ति कामः शिथिलतरवीशीतकिरणा स्मरो हंस सग्रस्तदनुज परामारहरयः अमीरुल्लेखाभिस्त्रिशिवरवसाने सुघटिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मी कृतयमिदमागे तव मनो निधायेके नित्ये निरवधि महाभोगरसिका जपन्ति त्वां चिन्तामणिगुणनिबद्धा शबलयः शिवाग्नो जुवन्तः सुरविकृतधाराहुतिशते शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम्
अत शेषशेषीत्ययमुभयसाधारणतया स्थितसम्बन्धो वा समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमि स्वयि परिणतायां नहि परां त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं हरमहिषि भावेन बिभृशे तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनामभिषये निरालोके लोके निवसति भालोकभवने विशुद्धो ते शुद्धा स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यसनिनीं ययोगान्त्यायान्त्यः शशिकिरणसारूप्यसरणीं विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्नीलसंवीतकमलमकरन्दे करसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्या परिणति यदा दत्ते दोषाद्गणमखिलमध्यापय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीरे संवर्तं जननि महतीं तां च समया यदा लोके लोकान् दहति महती क्रोधकलिले दयाद्राया दृष्टि शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिवृत्ति स्फुरनया स्फुरन्नानारत्नाभरणपरिणध्वेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपुरे कशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्य परया नवात्मानं वन्दे नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हेमं हिमगिरिसुते कीर्तयति यः सनीले यच्छायाच्छुरणशबलं चन्द्रशकलं तनुशोनासीरं किमिदमिति बध्नाति दिशनां धुनोतु ध्वान्तं न स्फुलितदलितेन्दीवरवनं घनं स्निग्धं श्लक्ष्णं चिकुरनिकुरुम्बं नव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनवाटी विटपिनां वहन्ति सिन्धूरं प्रबलकबरी भारतिमिरा दृशां गन्धर्वन्दी कृतमिव नवीनार्ककिरणं तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणी हरारे स्वाभाव्यादलिकुलः सश्रीभिरलके परितं ते वक्त्रं परिहस्यति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरमथन चक्षुर्मधुलिह ललाटं लावण्यद्युतिविमलमाभाति तवया द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रशकलं
विपर्या सन्न्यासादुभयकृतसन्धानमयितः सुधालेपस्फूर्ति परिणमतिराका हिमकरः भ्रुवोर्भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणे धनुर्मन्ये सव्येतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टो च स्थगयति निगूढान्तरमुमे अहसूति सव्यं तव नयनमर्कात्मकतया त्रियामा वामं ते सृजति रजनीनायकममुं तृतीया दृष्टिस्ते दरदलितहेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटचिरयोध्या कुवलये कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ति दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दे कभरितं कटाक्षव्याक्षेप भ्रमरकलभोकर्णयुगलम् अमुच्यन्तो दृष्ट्वा तव नवरसास्वादतरलो असूर्या संसर्गादलिकनयनं किञ्चिदरुणं शिवे सिंगाराद्रा तदितरमुखे कुसनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखी सुस्मेराते मयि जयति वृष्टि सकरुणा गते कर्णाभरणं गरतैव पक्ष्मानि ददति पुराम्बे तुष्टिता प्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोतं सकलिके तव कर्णाकृष्टा स्मरशरविलासं कलयतः स्थिता हेते सस्वं मुकुलितकरोत्तं समुकुता विभक्तत्रिवर्ण्यं व्यतिकलितनीलाम्बुजतया विभाति त्वन्नेत्रा त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरता रजसत्त्वं बिभ्रतम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दया मेत्रे नेत्रे अरुणधवलश्यामरुचिभिः न दर्शो नो गङ्गा तपनतनयेति ध्रुवममुं प्रयाणां तीर्थानां उपनयसि संवेदमनघे तवापर्णे कर्णे जपनयन वैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः शबरिका इयं च श्रीबद्धा शतपुटकमातं कुवलयं जहाति प्रत्यूषे निशि च विकटय्य प्रविशति निमेषोन्मेषाभ्यां प्रलयमुदयां याति जगति तवेद्याहु सन्तो दरनिधरराजन्यतनये त्वदुन्मेषाज्जातं जगति तमशेषं प्रलयतः परित्रातुं शक्ये परिणतनिमेषास्तव दृशः दृशादादीयस्या दरदलितनीलोत्पलरुचा दवीयासं दीनं स्तवय कृपया मामपि शिवे अनेनायं धन्यो भवति न च देहानिर्यता वनिर्वाहर्मे वा समकरनिपातो हिमकरः
केशामाधत्ते कुसुमसरकोदण्डकुतुकम् तिरश्रीनो यत्र श्रवणपथमुल्लङ्घ्य विलसा अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणा स्फुरद्गन्धा भोगा प्रतिफलितताटङ्गयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्याद्रुह्याद्यवमितसमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौसलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारसाधा चलितशिरसकुण्डलगणो झनत्कारे स्तारे प्रतिवचनमाचस्रैव ते असो नासावंश सुहीनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता शिशिरतरणि श्वासघटिका समेध्यायस्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्ताया तव सुदतिदं चक्षुरुचे प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता स्वबिम्बं त्रिबिम्बं प्रतिफलनरागादर्मितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबता चकोराणामासी दचिरसतया चञ्चुजडिमा अतस्ते शीतांशो अमृतलहरीमर्जयः पिबन्ति स्वच्छन्दं निशि निशि विषं काञ्चिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडनजडा जपा पुष्पच्छाया तव जननि देवा जयति सा यदग्रासीनायः स्वनिगमिषदक्षमयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानमृगशिरस्ते कवचिभिः निवृत्ते षण्डाशा त्रिपुरहर निर्माल्यविमुखे विरञ्चिद्रुपेन्द्रे शशिशिशिरकर्पूरधवला विलिप्यन्ते माता सववदनशाम्बूलशकला विपञ्चा गायन्ति विविधमगदानां पशुपते त्वया रते वक्तुं सनद्वचसा साधुवचने तदीये माधुर्ये कलरवाणि निजावेनां वाणी निचुलयति जोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरिशेनोदस्तं मूरधरपाणाकुलतया करव्राणं शम्भोर्मुखमुकुरवृन्दं गिरिसुते कथङ्कारं ब्रूमस्तवचिमुखमोपम्यरहितं भुजाश्लेषानित्यं पुरदमयितु कण्ठकवती तव देवा धत्ते मुखकमलनालश्रियमियं स्वयश्वेताकाला गर्भमुदजम्बालमलिना त्रिनालीलालित्यं वहति यलहो हारलतिका गले रेखास्तिस्रो गतिगमकटीते कनिपुने विवाहव्यानध्वनिगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागा
सहस्रं प्रथमगमनादन्दकरिपो चतुर्णावक्त्राणां समवयहस्तार्पणदिया नखानामुद्योते नवनगररागं विहसता कराणां ते कान्तिं कथय कथयामः कथं मे कया चेद्वा साम्यं गयदिव्यया हन्तकमलं यदि श्रीधरलक्ष्मी चरणकरलाक्षारुणदलं समं देवी स्कन्दविभवदनपीतं शरयुगं तवेदं न खेदं हरतु सततं प्रसृतमुखं यदा लोक्याशङ्का कलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन जलिति अमूते वक्षोजामृतरसमानीक्यकुतुको न सन्देहस्पन्दो न गपति पताके मनसिनः पिबन्तो ते यस्मादमिलितसङ्गमरसो कुमारावद्यापि विरगवनचञ्चं जनमनो वहन्यं वस्तम्भे मदनजकुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभो गोपिम्बाधररुचिभिरन्तः शबलिता प्रतापव्यामिश्रा पुरविजयिनः कीर्तिमिवति तव संयं मन्ये नीलगिरिकन्ये हृदयतः पयपारावारः परिवहति सारस्वतैव दयावत्या दत्तं द्रविडशिशुरा स्वाध्यवय कवीनां प्रौढानां कनिमनीयः कवयिता हरक्रोधज्वाला वलिमिरवलीडेन वपुषा गभीरे तेनाभि सरसिकृतसङ्गो मनसि जः समुद्रस्थो तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिक्ली यदेतत्कालिन्दी तनुतरतरङ्गाद्विधि शिवे कृशे मध्ये किञ्चित् जननि तव तद्भाति सुधियां विमर्दनन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशति वनाभिमुहरिणी शिरो गङ्गावर्तः सरमुकुलरोमावलिलता निजावालं कुण्डं कुसुमशरतेजो हुतभुजः रते लीलागारं किमपि तव नाभिं गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते अपसर्गशीनस्य स्तनतटपरेण क्लमजुषो नमन्मूर्ते नाभो बलिसुशनके श्रुष्यतैव चिरं ते मध्यस्य दुर्गितकटिनीतिरकरुणा समावस्थस्थेनो भवतु कुशलं शैलतनये उचो सद्यसीघटितपूर्वासविदुरो कषन्तो दोर्मूले कनककलशाभो कलयता तव तुम्भङ्गारुदरमवलग्नं तनुभुवा सिदानद्यं देवी त्रिवलिलवलिवल्लिभिरिव गुरुत्वं विस्तारं श्रीधरपरि पार्वती निजान्वितं वादाच्छिद्य त्वयि हरणरूपेण निदले अतस्ते विस्तीर्णो गुरुलयमशेषां वसुमती नित
प्राग्भारः सगयति लघुत्वं नयति च गरीन्द्राणां शून्यान् कनककदलीकाण्डपटली उभाभ्यामूलोभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमति पराजेतुं रुद्रं द्विगणसरगर्भो गिरिसुते निशम्भो जङ्घ्यते विषमविशिखो भारमकृता यदग्रे लक्ष्यन्ते दशशरफलापादयुगली नखाग्रच्छध्वानः सुरमकुटशाणो गनिष्ठिता श्रुतीनां मूर्धानो ददति तव योषे भरतया ममापेतो मातः शिरसि दयया देहि चरणो ययोपाद्यं पाथः पशुपति जटाजूटतटनी ययो लाक्षा लक्ष्मी अरुणहरिचूडामणिरुचि नमो वागं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनसङ्ख्ये वितरवे वृषाकृत्वा गोत्रस्खलनमतवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मीलितवता तुलाकोटिक्वानः किलिकिलितमीशानरिपुना इमानि हन्तव्यं हिमगिरिदताक्रान्तिचतुरो निशायां नेत्राणां निशि च परभागे च विशदो परं लक्ष्मीपात्रं श्रियमतिसृजन्तो समयिना सरोजं त्वत्पादो जननि जयत शीघ्रमिह किं पदं ते कान्तिना प्रपदमपदं देवि विपदा कथं नीतं सद्भिः कठिनकमठीखर्परतुला कथं वा हस्ताभ्यामुपयमनकाले पुरविदा यदा दायनस्तं दिशदि दयमानेन मनसा नखेर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः करुणां दिव्यानां हसतैव ते चण्डिशरणो फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमहनाय ददतो कदा काली मातः कथय कलितालक्तकरसं विरेयं वेद्यार्थी तव चरणनिर्नेदनजलं प्रकृत्या मूकानामपि च कविताकारणतया यदा धत्ते वाणी मुखकमलताम्बूलरसदा पदन्यासक्रीडा परिचयमिवारब्धु मनसः चरन्तस्ते खेलं भवनकलहंसा न जहति स्वविक्षेपे शिक्षा सुभगमनिमञ्जीरललितः चलादा चक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रोहिणहरिरुद्रेश्वरभृतः शिव स्वच्छाया कटिलकपटक्षदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशां दोक्तिकुतुकम् अरालाखेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्रे दृशदिव कठोरा कुशतटे दृशं तन्वी मध्ये पृथुरपि वरारोह विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा समानीतपद्या
निमशिनः ददाति त्वद्वक्त्र प्रतिफलनमश्रान्तविकचम् निरातङ्कं चन्द्रा निजहृदयपङ्केरुहमिव कलङ्ककस्तूरी रजनिकरबिम्बं जलमयम् कलाभिकर्पूरे मरकतकरण्डं निवेदितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रीतकुहरम् गतिर्भूयो भूयो निवेदयति नूनं तव कृते पुरारातिरन्तः पुरमसि ततस्त्वच्चरणयो सपर्या मर्यादा तरलकरणानां सुलभा तथापेते नीतः शतमखमुखासिद्धिमतुला तव द्वारोपान्तस्थितिभिरनिमाद्याभिरमरः कलत्रं मेघ्रातं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकेरपि धने महादेवं नीत्वा तव सति सतीनाम चरमे कुचाभ्यामासङ्गः कुलवकतरोरप्यसुलभः स्वदेहोद्भूतार्विर्निमाद्याभिरवितो निषेव्यां नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमेतें त्रिनयतो महासंवर्ताग्निर्विरचयति नीराजनविधिं गिरामाहुर्देवी द्रुहिणगृहिणीमागमविदो हरे पत्नीं पद्मामरसहचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनी सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी समुद्भूतस्थूलस्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पः कतिचन कदम्बद्युतिवपु हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्वविमला भवत्या ये भक्ता परिणतिरमीषामि यमुमे सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव शमितपशुपाशाव्यतिकरः परब्रह्माभिख्यं रसयति रसं त्वद्भजनवान् निधे नित्यस्मेरे निरवधि गुणे नीति निपुणे निराघातज्ञाने नियमपरचित्ते कनिलये नियत्याने मुक्ते निखिल निगमान्तस्तुतपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमा प्रदीपज्वालाभिर्निवसकरनीराजनविधि सुधासुते चन्द्रोपलजलदवैरर्घ्यरचना स्वकीये रम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वार्भिः स्वजननिवाचा स्तुतिरियम् त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते सस्वन् मुकुलितकरोतं समुकुटा नमस्ते